मित्राणि सम्प्रति वार्ताः श्रूयन्ताम्। लोकपथयानानां लोकार्पणम्। अहमदाबाद प्रधानी श्री नरेंद्र मोदी मंगलवासरे 85 कोटि रूप्यकाणां लोहपथयान योजनानाम् उद्घाटनं शंकुस्थापनं च कार्षयत्। तदा भाषमाणः सः लोहपथयान मार्गे एव मम जीवनम् आरब्धम्। तदा लोहपथयान सौकर्यं कथं दुष्टम् आसीत् इति अहं जाने। अस्माकं सर्वकारः देशनिर्माणस्य कार्यं करोति। अस्माकं तदेव उद्देश्यं न तु निर्वाचनस्य लक्ष्यीकरणम्। अस्माकं प्रयत्नान् केवलं निर्वाचनदृष्ट्या अवलोकन्ते, परं पूर्वजाः केचन अस्माकं प्रयत्नान् केवलं निर्वाचनदृष्ट्या अवलोकन्ते, परं पूर्वजाः यानि संकष्टानि अनुभवन् तानि अग्रिमसन्तानाः न अनुभवेयुः। अयं विचार एव मोदेः निश्चितता इति अभान्। श्रोतारः अग्रे सरामः। साक्षात् प्रसारः करिष्यते। बेंगलुरु अयोध्या नगरे बालरामाय प्रातः 4:30 मंगल निराजन सेवा क्रियते। तस्य कार्यक्रमस्य साक्षात् प्रसारः दूरदर्शन वाहिन्यां प्रति अहं क्रियते। 6:30 विशेष पूजायाः प्रसारः भविष्यति। भक्ताः अवलोकितुं शक्नुवन्ति इति अन्तर्जाले दूरदर्शन वाहिन्याः सन्देशो अदाय। साक्षात् निराजन दर्शनाय 20 जनानामेव अनुमतिः प्रदास्यते। श्रोतारः अग्रे सरामः। प्रधानिना अमेलित जेरूशेलम राष्ट्रीय भद्रता सूचकः अजीत डोवलः इस्रेल देशस्य प्रधानिना बेंजामिन नेतान्याहुना मिलित्वा गाजा प्रदेशस्य विचारान् मानवीय साहाय्यं च उद्दिश्य चर्चाम् अकार्षत्। वशीकृत जनानां विमोचन विचारोपि चर्चापथम् अनीयत। अपेक्षित वस्तूनां संप्रेषण द्वारा भारत देशः गाजा प्रदेशाय मानवीयं साहाय्यं प्रायच्छत्। प्रधानी नरेंद्र मोदी प्रमुखैः जागतिकनायकैः सह संपर्के विद्यते। श्रोतारः अग्रे सरामः। निर्वाचन स्पर्धायां यदुवीर ओडेयरः मैसूरु कोडगु लोकसभा क्षेत्राय प्रसिद्धः मैसूरु राजवंशस्थः श्री यदुवीर कृष्णदत्त चामराज ओडेयर वर्यस्य स्पर्धायाः साध्यता अस्ति। सांसद प्रताप सिंहस्य स्थाने यदुवीर कृष्णदत्त चामराज ओडेयर वर्यं लोकसभा निर्वाचने स्पर्धयितुं भारतीय जनता पक्ष विचारे वर्तते। मैसूरु महाराजेण निर्वाचन राजकीयस्य आगमने हरित संकेतः प्राप्तः। काशीतः आगता राजमाता श्रीमती प्रमोदा देवी सद्यः कालीन राजकीय स्थितीनां विषये सुदीर्घां चर्चाम् अकरोत्। वृत्तानुसारं सभानन्तरं यदुवीर कृष्णदत्त चामराज ओडेयर वर्यं निर्वाचने भागं वोढुम् आदिशत् इति ज्ञायते। श्रोतारः अग्रे सरामः। भारत शक्ति युद्ध क्रीडा नभषित। नवदेहली राजस्थान प्रान्तस्य पोखरान मध्ये मंगलवासरे भारत शक्ति युद्ध क्रीडा नाम्नी सैन्य शक्तिरनावरणं सञ्जातम्। अस्यां स्पर्धायां देशीयरीत्या निर्मितानाम् अभिवर्धितानां च शस्त्रास्त्राणां प्रदर्शनं युद्धविमानानां प्लवनं च अभवत्। प्रधानी अस्यां स्पर्धायां भागम् अवहत्। आत्मनिर्भर भारत परिकल्पनां क्रीडा एषा आप्नोत्। भारतस्य सेनाशक्तिं च प्रादर्शयत्। त्रयाणां सैन्यदलानां मुख्यः जनरल अनिल चौहान सेनानाम् उन्नताधिकारिणः भागम् अगृह्णन्। धनुस्सारंग भूषुण्डयः आकाश युद्ध तंत्रज्ञानं तेजस युद्ध विमानं K9 भूषुण्डयः स्वदेशी ड्रोन साधनानि पिनाक संयुक्त साधनानि नालाकार क्षिपणी विमुक्तः अल्पश्रेणी क्षेपणीनां प्रदर्शनं सञ्जातम्। कासाञ्चन समरनौकानां प्रदर्शनमपि अकार्यत्। तेजस युद्ध विमानस्य स्वदेशी ड्रोन साधनानाम् अपि उड्डयनादिकं प्राचलत्। श्रोतारः अद्यतनीया वार्ता अत्रैव समाप्यते। मिलामः पुनः अभिनववार्ताभिः सह श्वः तावत् मङ्गलं भवतु। जय तु संस्कृतं, जय तु भारतं, नमः संस्कृतम्।